नमो नमः। एकादश कक्षायाः ऋतिका इति संस्कृत पाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। मित्राणि, अद्य वयं चतुर्थ पाठस्य प्रथमं भागं पठामः। पाठस्य नाम अस्ति यशोधनानां हि यशोगरीयः। अस्मिन् शीर्षके चत्वारि पदानि वर्तन्ते, तानि च यशोधनानां हि यशः गरीयः चेति। मित्राणि, इदानीं शब्दार्थान् पश्यामः। यशोधनानाम् इत्यत्र यशोधन इति अकारान्त पुंलिङ्गे षष्ठी विभक्तौ बहुवचने च अस्ति, अर्थात् कीर्तिः एव धनं येषां तेषाम् इति। हि इति निश्चयार्थवाचकम् अव्ययपदम् अस्ति, अर्थात् एव इति। यशः इत्यत्र यशस् इति सकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च वर्तते, अर्थात् प्रसिद्धिः अथवा कीर्तिः इति। गरीयः, अत्र गुरुशब्दात् इयस् प्रत्ययः गरीयस् इति सकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च विद्यते, अर्थात् सर्वोत्कृष्टम् इति। शीर्षकस्य आशयः अस्ति कीर्तिः एव मनुष्यस्य अतुल्यं वास्तविकं श्रेष्ठं धनम् अस्ति। अत्र पाठस्य आरम्भे एका भूमिका दत्ता अस्ति, वयं तां भूमिकां पठामः। कृषिप्रधानाय भारतदेशाय गोः महत्त्वं सुविदितम् एव। इदम् एव कारणम् अस्ति यत् भारतीयसाहित्ये संस्कृत्यां च सर्वत्र गोः महत्त्वं प्रतिपादितं वर्तते। प्राचीनकाले राजानः गवां रक्षणार्थम् आत्मनः प्राणोत्सर्गम् अपि कर्तुं तत्पराः भवन्ति स्म। महाकविकालिदासेन एतस्य उदाहरणं महाकाव्ये रघुवंशे सम्यक् प्रतिपादितम्। अयोध्यायाः महाराजः दिलीपः गुरोः वसिष्ठस्य आदेशेन आश्रमे एव स्थित्वा नन्दिनी नाम्न्याः धेन्वाः सेवाम् अकरोत्। तस्याः रक्षणार्थम् आत्मनः प्राणान् अपि त्यक्तुम् उद्यतः जातः। सा एव घटना अत्र नाटकरूपेण प्रस्तुतीकृता वर्तते। पठामस्तावत् एकांकी नाटकं यशोधनानां हि यशोगरीयः। इदानीं केचन शब्दार्थान् भावं च अवगच्छामः। सुविदितम् इत्यत्र सु उपसर्गः विद् धातुः क्त प्रत्ययः सुविदित इति अकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् प्रसिद्धम् इति। संस्कृत्याम् इत्यत्र संस्कृति इति इकारान्त स्त्रीलिङ्गे सप्तमी विभक्तौ एकवचने च अस्ति, अर्थात् परम्परायाम् इति भावः। प्रतिपादितम् इत्यत्र प्रति उपसर्गः पद धातुः णिच् क्त प्रत्ययौ प्रतिपादित इति अकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् प्रदत्तम् वर्णितम् इति। कर्तुम् इति कृ धातुः तुमुन् प्रत्ययः अव्ययपदम् अस्ति, अर्थात् करणार्थम् करणाय वा इति। वसिष्ठस्य इत्यत्र वसिष्ठ इति अकारान्त पुंलिङ्गे षष्ठी विभक्तौ एकवचने च अस्ति, अर्थात् वसिष्ठ ऋषेः इति। स्थित्वा इत्यत्र ष्ठा धातुः क्त्वा प्रत्ययः अव्ययपदम् अस्ति, अर्थात् वासं कृत्वा अथवा उषित्वा इति। नन्दिनी नाम्न्याः इत्यत्र नन्दिनी नाम्नी इति ईकारान्तस्त्रीलिङ्गे षष्ठी विभक्तौ एकवचने च अस्ति, अर्थात् नन्दिनी इति नामधेयायाः इति। धेन्वाः इत्यत्र धेनु इति उकारान्तस्त्रीलिङ्गे
षष्ठी विभक्तेः एकवचने च अस्ति अर्थात गोः इति त्यक्तुम् इत्यत्र त्यज धातुः तुमुन् प्रत्ययः अव्ययपदम् अस्ति अर्थात त्यागं कर्तुम् इति मित्राणि चित्रं पश्यन्तु अस्मिन् चित्रे राजा दिलीपः सिंहः नन्दिनी च सन्ति राजा दिलीपः सिंहात् नन्दिनीं रक्षति अधुना प्रश्नोत्तर माध्यमेन भावं अवगच्छामः एषः कः अस्ति एषः सिंहः अस्ति एषः कः अस्ति एषः राजा दिलीपः अस्ति एषा का अस्ति एषा नन्दिनी गौः अस्ति राजा दिलीपः किं करोति राजा दिलीपः नन्दिनीं रक्षति स्थानं घनं वनम् अस्ति समयः मध्याह्नवेला अपि अस्ति अधुना पाठस्य आलेखवाचनं कुर्मः नन्दिनीम् अनुगच्छन् दिलीपः प्रविशति आत्मकथम् अहो प्रकृत्याः सौन्दर्यं विलक्षणम् एषा कलकलनिनादनी भागीरथी द्रुतवेगेन प्रवहति पुरतः हिमाच्छन्नः गिरिराजः कुसुमैः समृद्धाः तरवः पक्षिणां कलरवैः चित्तं हरन्ति नेपथ्ये सिंहगर्जना भवति अये सिंहः प्राप्तः आशंकां नाटयन् अत्र नन्दिनी न दृश्यते कुत्र नुगता भवेत् पश्यामि एनाम् त्वरितं परिक्रम्य हा धिक् सिंहेन आक्रांता नन्दिनी क्रन्दति रक्षामि एनाम् धनुः उद्यम्य आकाशभाषितम् तिष्ठरे तिष्ठ दुरात्मन् आर्तानां परित्राणम् इक्ष्वाकूणां कुलव्रतम् त्वां दण्डयितुम् एषः दिलीपः समुपस्थितः किं वदसि मया रुचिकरं भोजनं प्राप्तम् इति नैव नैव त्वां हत्वा कां रक्षामि निशंगात् शरं निष्कासयितुम् इच्छति आत्मगतम् अये किमिदं जातम् मम हस्तः शरे सक्तः जातः हा बलं प्रयुज्य अपि हस्तं मोचयितुं न प्रभवामि अधुना किं करोमि कथम् एनां रक्षामि मनुष्यवाचा माम हन्तुम् इच्छसि पश्य तव शक्तिः मया प्रतिरुद्धा वायुवेगः पादपान् उन्मूलयितुं शक्नोति न तु पर्वतान् जानासि किम् ओहम् कथं न जानामि त्वं दुष्टः आततायी च राजन् श्रूयतां तावत् भगवता शंकरेण एतस्य वनस्य रक्षार्थं नियुक्तः किं करोस्मि मम नाम कुम्भोदरः अद्य सौभाग्यात् मम व्रतस्य पारणायै एषा धेनुः स्वयम् उपस्थिता हे मृगराज भगवान् शिवः ममापि आराधनीयः देवः किन्तु भवान् एतां हन्तुं न अर्हति एषा मम गुरोः वसिष्ठस्य कामधेनुः संसारे मनसापि कश्चित् अस्याः अनिष्टं कर्तुं न शक्नोति भवता तु रुद्रौजसा अस्यां प्रहारः कृतः किं तेन यदि अस्याः विनाशेन गुरुः क्रुद्धः भवति तर्हि अन्याः कोटिशः गाः प्रदाय तं तोषयितुम् अर्हति भवान् नैतत् शक्यम् त्वं मम शरीरेण क्षुधां शमय गां च परिमुञ्च किमेवम् एकस्याः धेनोः कृते प्राणानपि दातुम् उद्यतोऽसि शृणु राजन् एकातपत्रं जगतः प्रभुत्वं नवं वयः कान्तमिदं वपुश्च अल्पस्य हेतोः बहुहातुमिच्छन् विचारमूढः प्रतिभासि मे त्वम्
अहं मूढो वा बुधो वा एतत् परिहाय धेनुं मञ्चतु भवान्। राजन्, त्वां न हन्तुम् इच्छामि, त्वं तु अहिंस्यः। किमप्यहिंस्यस्तव चेन्मतोऽहम्, यशः शरीरे भव मे दयालुः। एकांत विध्वंसिषु मद्विधानाम्, पिण्डेष्वनास्था खलु भौतिकेषु। तथास्तु, अद्याहं तव देहेन क्षुधां शमयामि, गां च मुञ्चामि। अनुगृहीतः अस्मि, आत्मकृत्यं सम्पादय। नृपः दिलीपः भूमौ अधोमुखः तिष्ठति, सहसा आकाशात् तस्मिन् पुष्पवृष्टिः भवति। वत्स, उत्तिष्ठ, प्रसन्नास्मि ते। उत्थाय। मातः, क्वासौ सिंहः, सः न दृश्यते। सस्नेहम्। पुत्र, सः तु मायासिंहः आसीत्, तव भक्तिं परीक्षितुं मयैव प्रकटीकृतः। नूनं तव भक्तिः अपूर्वा, त्वं सफलकामः भूत्वा चक्रवर्तिनं पुत्रम् आप्नुहि। अनुगृहीतः अस्मि, भवत्याः आशीर्वचनेन लब्धं मया सर्वम्। उभौ आश्रमं प्रति परिक्रामतः। पटाक्षेपः। भोमित्राणि, साम्प्रतं पाठस्य भावम् अवगच्छामः। वाक्यम् अस्ति, नन्दिनीम् अनुगच्छन् दिलीपः प्रविशति। सर्वप्रथमं शब्दार्थान् अवगच्छामः। नन्दिनीम् इत्यत्र नन्दिनी इति ईकारान्तस्त्रीलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति, अर्थात् कामधेनुम् अथवा गाम् इति। अनुगच्छन् इत्यत्र अनु उपसर्गः गम् धातुः शत्रिप्रत्ययः अनुगच्छत् इति तकारान्त विशेषणवाचक पुंलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् अनुसरन् इति भावः। दिलीपः इत्यत्र दिलीप इति अकारान्त पुंलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् सूर्यवंशीय नृपः इति। प्रविशति इत्यत्र प्र उपसर्गः विश् धातुः लट् लकारस्य प्रथमपुरुषस्य एकवचनरूपं विद्यते। प्रवेशं करोति इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। प्रविशति अर्थात् प्रवेशं करोति। कः प्रवेशं करोति? दिलीपः प्रवेशं करोति। किं कुर्वन् दिलीपः प्रवेशं करोति? अनुगच्छन् दिलीपः प्रवेशं करोति। अनुगच्छन् इत्यनेन कः अभिप्रायः अस्ति? अनुगच्छन् इत्यनेन पृष्ठे गच्छन् इति अभिप्रायः अस्ति। काम् अनुगच्छन् दिलीपः प्रवेशं करोति? गाम् अनुगच्छन् दिलीपः प्रवेशं करोति। मित्राणि, अग्रिमं वाक्यं पश्यामः। दिलीपः आत्मगतम्। अहो, प्रकृत्याः सौन्दर्यं विलक्षणम्। एषा कलकलनिनादिनी भागीरथी द्रुतवेगेन प्रवहति। पुरतः हिमाच्छन्नः गिरिराजः। कुसुमैः समृद्धाः तरवः पक्षिणां कलरवैः चित्तं हरन्ति। अत्र वाक्यानि सन्ति, आत्मगतम्। अहो, प्रकृत्याः सौन्दर्यं विलक्षणम् अस्ति। एषा कलकलनिनादिनी भागीरथी द्रुतवेगेन प्रवहति। पुरतः हिमाच्छन्नः गिरिराजः अस्ति। कुसुमैः समृद्धाः तरवः पक्षिणां कलरवैः चित्तं हरन्ति। अत्र प्रथमं वाक्यम् अस्ति, आत्मगतम्। अहो, प्रकृत्याः सौन्दर्यं विलक्षणम् अस्ति। अस्मिन् वाक्ये सौन्दर्यं विशेष्यपदं, विलक्षणम् इति विशेषणपदम् अस्ति। परस्परं
विशेष्य विशेषण भावः अस्ति। अधुना शब्दार्थान् पश्यामः। आत्मगतम् इत्यत्र आत्मगत इति अकारान्त विशेषणवाचकपदस्य प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् मनोगतम् अथवा स्वगतम् इति। अहो इति विस्मयबोधक अव्ययपदम् अस्ति। आश्चर्यम् इति भावः। प्रकृत्याः इत्यत्र प्र उपसर्गः क्रि धातुः क्तिन् प्रत्ययः प्रकृति इति इकारान्तस्त्रीलिङ्गे षष्ठी विभक्तौ एकवचने च अस्ति, अर्थात् मायायाः अथवा जगतः उपादानकारणम् इति भावार्थः। सौन्दर्यम् सौन्दर्य इति अकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् रमणीयता अथवा मनोहरता इति। विलक्षणम् इत्यत्र विलक्षण इति अकारान्त विशेषणवाचक नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् असाधारणम् अथवा विभिन्न रूपधारकम् इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। प्रकृत्याः इति पदेन कः भावः अस्ति? प्रकृत्याः इति पदेन मायायाः अथवा संसारस्य उपादानकारणम् इति भावः अस्ति। प्रकृत्याः सौन्दर्यं कीदृशम् अस्ति? प्रकृत्याः सौन्दर्यं विलक्षणम् अस्ति। विलक्षणम् इति पदेन कः भावः अस्ति? विलक्षणम् इति पदेन विभिन्नरूपधारकम् इति भावः अस्ति। सौन्दर्यं दृष्ट्वा दिलीपः किम् अनुभूतवान्? सौन्दर्यं दृष्ट्वा दिलीपः आश्चर्यम् अनुभूतवान्। अहो, प्रकृत्याः सौन्दर्यं विलक्षणम् इति कः चिन्तयति? अहो, प्रकृत्याः सौन्दर्यं विलक्षणम् इति दिलीपः चिन्तयति। द्वितीयं वाक्यम् अस्ति, एषा कलकलनिनादिनी भागीरथी द्रुतवेगेन प्रवहति। एतस्मिन् वाक्ये एषा कलकलनिनादिनी च विशेषणवाचकपदे स्तः। भागीरथी इति विशेष्यपदम् अस्ति। अधुना शब्दार्थान् अवगच्छामः। एषा अर्थात् इयम् इति। कलकलनिनादिनी इत्यत्र कलकल नि उपपदात् नद् धातोः घञ् प्रत्ययः इन् प्रत्ययः कलकलनिनादिनी इति। कलकल अर्थात् मधुरध्वनिं कुर्वती इति। निनादिनी इति ईकारान्त विशेषणवाचकस्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् शब्दं कुर्वती इति। भागीरथी इत्यत्र ईकारान्तस्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् गंगा इति भावः। द्रुतवेगेन अत्र द्रुतवेग इति अकारान्त पुंलिङ्गे तृतीया विभक्तौ एकवचने च अस्ति, अर्थात् शीघ्रगत्या इति। प्रवहति इत्यत्र प्र उपसर्गः वह धातुः लट् लकारस्य प्रथमपुरुषस्य एकवचने च अस्ति, अर्थात् क्षरति अथवा वहति इति। अधुना प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। प्रवहति अर्थात् क्षरणं करोति। का प्रवहति? गंगा प्रवहति। एषा गंगा किं कुर्वती प्रवहति? एषा गंगा मधुरशब्दं कुर्वती प्रवहति। एषा गंगा मधुरशब्दं कुर्वती कथं प्रवहति? एषा गंगा मधुरशब्दं कुर्वती द्रुतवेगेन प्रवहति। तृतीयं वाक्यम् अस्ति, पुरतः हिमाच्छन्नः गिरिराजः अस्ति। अत्र हिमाच्छन्नः विशेषणवाचकपदं, गिरिराज विशेष्यवाचकपदम् अस्ति। अधुना शब्दार्थान् अवगच्छामः। पुरतः इति अव्ययपदम् अस्ति, अग्रे अथवा समक्षम् इत्यर्थः। हिमाच्छन्नः इत्यत्र हिमपूर्वः आ उपसर्गः छद् धातुः क्त प्रत्ययः हिमाच्छन्न इति अकारान्त पुंलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति,
अर्थात् हिमेन आच्छादितः इति। गिरिराजः इत्यत्र गिरिराज इति अकारान्त पुंलिंगे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् हिमालयः इति भावः। अधुना प्रश्नोत्तर माध्यमेन भावं अवगच्छामः। अग्रे कः अस्ति? अग्रे हिमालयः अस्ति। हिमालयः कस्य अग्रे अस्ति? हिमालयः दिलीपस्य अग्रे अस्ति। दिलीपस्य अग्रे कीदृशः हिमालयः अस्ति? दिलीपस्य अग्रे हिमेन आच्छादितः हिमालयः अस्ति। चतुर्थं वाक्यम् अस्ति, कुसुमैः समृद्धाः तरवः पक्षिणां कलरवैः चित्तं हरन्ति। अधुना शब्दार्थान् पश्यामः। कुसुमैः इत्यत्र कुसुम इति अकारान्त नपुंसकलिङ्गे तृतीया विभक्तौ बहुवचने च अस्ति, अर्थात् पुष्पैः। समृद्धाः इत्यत्र सम उपसर्गः ऋद् धातुः क्त प्रत्ययः समृद्ध इति अकारान्त पुंलिङ्गे प्रथमा विभक्तौ बहुवचने च अस्ति, अर्थात् युक्ताः अथवा परिपूर्णाः इति। तरवः इत्यत्र तरु इति उकारान्त पुंलिङ्गे प्रथमा विभक्तौ बहुवचने च अस्ति, अर्थात् वृक्षाः इति। पक्षिणाम् इत्यत्र पक्षिन् इति नकारान्त नपुंसकलिङ्गे षष्ठी विभक्तौ बहुवचने च अस्ति, अर्थात् खगानाम् इति। कलरवैः इत्यत्र कलरव इति अकारान्त पुंलिङ्गे तृतीया विभक्तौ बहुवचने च अस्ति, अर्थात् मधुरमन्दध्वनिभिः इति। चित्तम् इत्यत्र चित्त इति अकारान्त नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् हृदयम् इति। हरन्ति इत्यत्र हर धातुः लट् लकारस्य प्रथमपुरुषस्य बहुवचनरूपं विद्यते, अर्थात् नयन्ति इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। हरन्ति अर्थात् नयन्ति। के नयन्ति? तरवः नयन्ति। कीदृशाः तरवः नयन्ति? समृद्धाः तरवः नयन्ति। समृद्धाः इत्यनेन कः अभिप्रायः अस्ति? समृद्धाः इत्यनेन परिपूर्णाः इति अभिप्रायः अस्ति। कैः समृद्धाः तरवः नयन्ति? कुसुमैः समृद्धाः तरवः नयन्ति। कुसुमैः इत्यनेन कः भावः अस्ति? कुसुमैः इत्यनेन पुष्पैः इति भावः अस्ति। कुसुमैः समृद्धाः तरवः किं नयन्ति? कुसुमैः समृद्धाः तरवः हृदयं नयन्ति। अन्यैः कैः युक्ताः तरवः हृदयं नयन्ति? अन्यैः कलरवैः युक्ताः तरवः हृदयं नयन्ति। केषां कलरवैः युक्ताः तरवः हृदयं नयन्ति? पक्षिणां कलरवैः युक्ताः तरवः हृदयं नयन्ति। मित्राणि, अग्रिमं वाक्यं पश्यामः। नेपथ्ये सिंहगर्जना भवति। अये सिंहः प्राप्तः, आशंकां नाटयन्। अधुना शब्दार्थान् पश्यामः। नेपथ्ये इत्यत्र नेपथ्य इति अकारान्त नपुंसकलिङ्गे सप्तमी विभक्तौ एकवचने च विद्यते इति, अर्थात् नाटके तु यवनिकायाः पृष्ठे इति। सिंहगर्जना इत्यत्र सिंहगर्जना इति आकारान्त स्त्रीलिङ्गे प्रथमा विभक्तौ एकवचने च अस्ति, अर्थात् सिंहस्य गर्जना अथवा ध्वनिः इति। अये इति सम्बोधनार्थक अव्ययपदम् अस्ति, अर्थात् अरे इति। सिंहः अर्थात् क्रूरपशुवाचकः इति भावः। प्राप्तः अर्थात् आगतः इति। आशंकाम् अर्थात् संदेहम् इति। नाटयन् अर्थात् अभिनयं कुर्वन् इति। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। किं भवति? सिंहगर्जना भवति। सिंहगर्जना कुत्र भवति? सिंहगर्जना नेपथ्ये भवति। नेपथ्ये इत्यनेन कः भावः अस्ति?
नेपथ्ये इत्यनेन यवनिकायाः पृष्ठे इति भावः अस्ति। सिंहगर्जनां श्रुत्वा दिलीपः किं करोति? सिंहगर्जनां श्रुत्वा दिलीपः नृत्यं करोति। मित्राणि, अग्रिमं वाक्यं पश्यामः। अत्र नन्दिनी न दृश्यते, कुत्र नु गता भवेत्? पश्यामि एनाम्। इदानीं शब्दार्थान् पश्यामः। अत्र अर्थात् वने इति भावः, नन्दिनी अर्थात् गौः इति, दृश्यते इत्यत्र दृश् इति परस्मैपदी धातुः, कर्मवाच्ये लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तरूपं विद्यते अर्थात् अवलोक्यते इति भावः। नु इति अव्ययपदम् अस्ति अर्थात् सन्देहः अथवा अनिश्चयात्मकता अथवा प्रश्नवाचकद्योतकः इति। गता अर्थात् गतवती, भवेत् अर्थात् भवतु, पश्यामि इत्यत्र दृश् इति परस्मैपदी धातुः लट्लकारस्य उत्तमपुरुषस्य एकवचनरूपम् अस्ति अर्थात् अवलोकयामि इति। एनाम् इत्यत्र इदम् इति मकारान्त सर्वनाम स्त्रीलिङ्गे द्वितीया विभक्तौ एकवचने च अस्ति अर्थात् इमाम् नन्दिनीम् इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। न दृश्यते अर्थात् न अवलोक्यते। का न अवलोक्यते? नन्दिनी न अवलोक्यते। नन्दिनी कुत्र न अवलोक्यते? नन्दिनी अत्र अर्थात् वने न अवलोक्यते। वने नन्दिनी केन न अवलोक्यते? वने नन्दिनी दिलीपेन न अवलोक्यते। दिलीपः किं चिन्तयति? दिलीपः नन्दिनी कुत्र नु गता भवेत् इति चिन्तयति। कुत्र नु गता भवेत् इत्यनेन कः भावः अस्ति? कुत्र नु गता भवेत् अर्थात् नन्दिनी कुत्र गतवती इति भावः अस्ति। नु इति अव्ययेन कः आशयः अस्ति? नु इति अव्ययेन सन्देहः इति आशयः अस्ति। पश्यामि अर्थात् अवलोकयामि, अवलोकयति। कः अवलोकयति? दिलीपः अवलोकयति। दिलीपः काम् अवलोकयति? दिलीपः नन्दिनीम् अवलोकयति। एनाम् इति सर्वनामपदं कस्याः कृते प्रयुक्तम्? एनाम् इति सर्वनामपदं नन्दिन्याः कृते प्रयुक्तम्। मित्राणि, अग्रिमं वाक्यं पश्यामः। त्वरितं परिक्रम्य हा धिक् सिंहेन आक्रांता नन्दिनी क्रन्दति। इदानीं शब्दार्थान् पश्यामः। त्वरितम् अर्थात् शीघ्रम् इति, परिक्रम्य अर्थात् परिभ्रम्य इति, हा धिक् इति धिक्कारवाचक अव्ययपदम् अस्ति अर्थात् हाय धिक्कारः इति। आक्रांता इत्यत्र आ उपसर्गः, क्रम धातुः, त प्रत्ययः, टाप् प्रत्ययः, आक्रांता इति आकारान्त स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने च अस्ति अर्थात् आक्रमणं कृतम् अथवा प्रहृता इति। क्रन्दति इत्यत्र क्रन्द धातुः लट् लकारस्य प्रथमपुरुषस्य एकवचनान्तम् अस्ति अर्थात् रोदिति अथवा क्रन्दनं करोति इति भावः। अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। आक्रांता अर्थात् आक्रमणं कृतवान्। कः आक्रमणं कृतवान्? सिंहः आक्रमणं कृतवान्। सिंहः कुत्र आक्रमणं कृतवान्? सिंहः नन्दिन्याम् आक्रमणं कृतवान्। तत्पश्चात् नन्दिनी किं करोति? तत्पश्चात् नन्दिनी क्रन्दनं करोति। मित्राणि, एतावता अस्माभिः ऋतिका प्रथमः भागः इति संस्कृतपाठ्यपुस्तकस्य चतुर्थपाठस्य प्रथमः भागः पठितः। अग्रिमे द्वितीयभागे पुनः मिलामः। धन्यवादः।